अतिरुद्र महायज्ञ पुरुषा पुरुषोत्तम साई देवा पूर्णावतारा देवा सत्य साई गुरु महादेवा शंभो शंकर साम सदा शिव ईश्वरा साई देवा महाकालममलेश्वरं जनाथ भीमशङ्करं रामेशं नागेश्वरं विश्वेशं त्र्यम्बकेश्वरं केदारं पुष्पेश्वरं This Atirudra Mahayagnam is no ordinary yagnam. This is the highest form of worship to Lord Shiva. This yagnam assumes even greater significance because we, the privileged ones, are actually going to be a witness to seeing it all happen in the immediate divine presence of Lord Shiva himself. Today, we are here because Swami went through so many minute details towards the conclusion of all the preparations and has himself got the yagna started through his physical presence here. Sage Satatapa, in his Maharnava Karna Vipaka, he has given a beautiful description of this, wherein he identifies 4 important stages of offering prayers to Rudra: Rudra, Rudraikadashini, Maharudra and Atirudra. Atirudra is the topmost level of offering our prayers to that Lord Rudra. See, one person chanting 11 times the Rudra with one chamaka, that becomes Rudra. If it is multiplied by 11, it becomes Rudraikadashini. If Rudraikadashini is multiplied by 11, it becomes Maharudra. And if Maharudra is multiplied by 11, it becomes Atirudra. That means it may be 1,331 priests one day chanting 11 times Rudra and 1 time Chamaka, it becomes Atirudra. Or 11 priests for 121 days, if they repeat, it becomes Atirudra. Or 121 priests repeating the in a similar fashion 11 times a day and 11 days continuously, it becomes Atirudra. That means to say 14,641 times of Namaka Parayana with 1,331 times of Chamaka Parayana. That becomes Atirudra. Vidyaparam Deva Param Tadeva Lakshmi
शृणुयाम देवाः ब्रह्मस्य माक्षभिर्यजत्राः गन्धस्तनोभिः यजेम देवहितय्यदायोः अस्मिन् इन्द्रो वृद्धश्रवाः स्पोषा विश्ववेदाः अस्मिनस्ताक्षो अरिष्टनेमिः अस्मिनो बृहस्पतिर्दधातु वीर्यस्य श्रीमदादिपरमेश्वरस्य अचिन्त्यापरिमितशक्त्याभ्रियमाणस्य महाजलविघमध्ये परिभ्रममाणामनेककोटिब्रह्माण्डानामेकतमे व्यक्त पृथिवी महादङ्कार सद्यो जातवामदेव घोर तत्पुरुष ईशानादिपञ्चब्रह्मलीला पृथिव्यप्तेजो वायुराकाशाद्यावरणेरावृते महापातकादि समस्त पापक्षयार्थं सकल रोगबाधा निवारणार्थं सर्वसंपदायुरारोग्य पुत्र पौत्र पशु विद्याधन धान्यादि समस्त ऐहिकामुष्मिक फल प्राप्त्यर्थं सकल पीडा निवारणार्थं चतुर्विध पुरुषार्थ सिद्ध्यर्थं समस्त पीडा परिहार द्वारा लोक कल्याणार्थं अस्य देवदेवता सार्वभौमस्य अखिलाण्ड कोटि ब्रह्माण्ड नायकस्य सर्वमंगल दिव्यमंगल विग्रहस्य निखिल जगदाधारस्य भगवतः श्री साई परमेश्वरस्य अनवरत प्रसाद संपादनार्थं श्री रुद्रस्य प्रत्यावृत्ति एकैकजवान् समकानुवाका सहितं एकचत्वारिंशदुत्तरशतकानिकचतुर्दशसहस्रसङ्ख्यातः श्री रुद्रमन्त्रावृत्ति रूपम् अतिरुद्रजपाख्यं शिवाराधन कर्म पूर्वोत्तर गोदान सहितं अद्य प्रभृति एकादशभ्यः अहोभिः श्री रुद्रजपहोमाञ्च एकादश कुण्डैः आचार्यादिरुद्रिभ्यः अतिरुद्रमहायागञ्च करिष्ये निर्विघ्नेन परिसमाप्त्यर्थम् उत्तरोत्तराभिवृद्ध्यर्थं श्री महागणपति पूजाञ्च करिष्ये। ओम सुमुखश्चैकदन्तश्चाकपिलो जलगन्धः लम्बोदरस्य विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यप्रकेत् शृणुयादपि हरिद्राबिम्बे ओम भूः गणपतिमावाहयामि ओम भुवः गणपतिमावाहयामि ओम सुवः गणपतिमावाहयामि ओम भूर्भुवस्सुवः गणपतिमावाहयामि गणाधिपाय नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि पादारविन्दयोः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि अस्मात् परं न परमस्ति किञ्चित् यस्मान्नानीतो नद्यायोऽस्ति कश्चित् वृक्षैव स्तब्धो दिवि तिष्ठत्येकस्तेनेदं पूर्णं पुरुषेण सर्वम् विराजनं दर्शय अन्तरहेनं क्रियाहेनं भक्तिहेनं जलाधिपा यत्पूजितं मया देव परिपूर्णं तदस्तु मे मया पूजया सपरिवार समेत वरुणः प्रीयतां सान्निध्यं कुरु सर्वेषु कालेषु समस्तदेशेषु शेषु कार्येषु ईश्वरेश्वरः नमोऽस्तु सर्पेभ्यो एके च पृथिवे मना अन्तरिक्षे ये दिविदेभ्यः सर्पेभ्यो नमः ये रोचने दिवो ये वासो यस्य रश्मिषु येषामभ्युदश्रुतन्नेभ्यः सर्पेभ्यो नमः वसोन् रुद्रानादित्यान् मरुतोपसाध्य भारतकं भूत्वा प्रकारं भ्रमते पुंसां क्षकारं रक्षमेव च सकारं सूतकन्नास्ते त्रकारं रिपुनाशनं रक्षासूत्रमिति ज्ञेयं सर्वकामफलप्रदम् पदा दिवमुञ्चत स्नात्वे मलादिवा पश्यन्तमैनसः गौयोदकस्नानं समर्पयामि काण्डात् काण्ड
करोहन्ते परुषः परुषः परे देवानो दूर्भे प्रतनसहस्रेण शतेन च कषायोदकेन स्नपयामि अस्त्रपरमा देवी शतमूला शताङ्कुरा सर्वगो हरतु मे पापं दूर्वादुःस्वप्ननाशिनी पल्लवोदके नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः करिष्यमाण सा ईश्वर प्रतिष्ठापनांगभूतम् सूतक परिहारार्थं क्षीरादिवासाख्यं कर्म करिष्ये समुद्र राजतनयां श्रीरंगदामेश्वरीं यासे भूत समस्त देववनितां लोकैकदीपाङ्कुरां मन्दकटाक्षलब्धविभव ब्रह्मेन्द्र गंगाधरां वन्दे मुकुन्दप्रिया जयलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती वराङ्कुशोपाशमपैति मुद्राङ्करैर्वहन्तीं कमलासनस्था सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके महादेव्यै च विद्महे विष्णुपत्नी च धीमहि आयतनवान् भवति आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽसुनावं प्रतिष्ठितां वेद पुष्पावते प्रसोवते फलिनीरफलाभुता अश्वा इव सजिद्वरेर्वीरधः पालविष्णवः याः फलिनीर्या अफला अपुष्पाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्जन्त्वगुंहसः पुष्पफलादिवासमुहूर्तः शुभमुहूर्तोऽस्त्वित्य न गृह्णन्तु शांति कुंभ तं वा एतगुं सप्तहोतगं सन्तं चतुर्होतेत्यचक्षते परोक्षेण तमब्रवीत् स्वयेनाख्यातारयिते तस्माच्चुश्रोच पुत्राणागमृध्यतमः मेदिष्टो ब्रह्मणो भवते सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव सर्वभूतानां ब्रह्मा
आदित्ये चन्द्रवर्णना प्राणलिङ्गेश्वरा लिङ्गेश्वरा लिङ्गेश्वरा प्राणलिङ्गेश्वरा साई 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 लिङ्गेश्वरा लिङ्गेश्वरा தாயும் நீயே தாயும் நீயே தந்தை நீயே தாயும் நீயே தந்தை நீயே சங்கரனே அடியே தாயும் நீயே தந்தை நீயே சங்கரனே அடியே ஆயமாய காயந்தனுள் ஆயமாய காயல் தன்னுள் ஐவர் நின்று ஒன்றலோட்ட மாயமே என்று மாயமே என்று அஞ்சுகின்ற சங்கரனே
சங்கரனே சங்கரனே மாயமே என்று அஞ்சுகின்ற வழிவலும் மேயவனே தாயும் நீயே தந்தை நீயே சங்கரனே அடியே சங்கரனே அடியே சங்கரனே அடியே तपन्नपामायतनम् आयतनवान् भवते योमश्शतपथ आयतनं वेद आयतनवान् भवते आपो वा अमश्शतपथ आयतनवान् भवते य एवं वेद
आयतनवान् भवति आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणिवायतनं भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो मे नक्षत्राणामायतनम् सूर्य आदित्यो न प्रभावात्यक्षरम् सत्यं वै तत्र समापोज्योतिरसोऽमृतं ब्रह्मभोर्भुवस्वरो भास्करेण रजसा वर्तमानो निभेषयन्नमृतं मर्त्यं च हिरण्येन सवितारथेन देवो याति भुवना विपश्यन् इन्दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत चद्विपदा निष्क्रेतो यज्ञं भागमेतु रागस्पोजाय ज्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् आदित्यैर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोत्रभ्यो महिकोत्मा रुजासि भूयिष्ठभाजो धने ब्रह्म प्रवादिष्मतन्नो touching the lotus feet of Bhagavan, I have a few words to say in connection with the rituals which were performed earlier. Today, all of us, we are so fortunate in a sense that two things which are very, very essential for any Mahayajna have been realized not only in the presence but by his own participation. That is the uniqueness that you find. After having the connected rituals like the Netron Milana, the Kala Homa, the Anga Homa, the Kala Avahana, etc., Bhagavan himself was present to have the Prana Pratishtha of that Shivalingam, which is named hereafter as Saishvara. See here, the procedure that is followed, it is purely according to Shaivagama. The Shivagni Mukham that has been suggested here and that has been taken up, and it is only as per the Shaivagama procedure, the entire program, it will be continued for the rest of the days. This is a unique opportunity, and I think that we have to wait for so many days to have this kind of combination of commencing this Atirudra Mahayaga on the day of Shravana Nakshatra and concluding it on the day of the Aridra Nakshatra. That is the uniqueness, and I think that all of us, yesterday I said that probably the Devas must have been feeling jealous about us. So hereafter the lingam is ready for the Panchamrita Abhishekam and the Rudra Abhishekam, and thereafter the Agni that will be divided to the other 10 Homakundas, and thereby it is protected for 11 days. It is only on the 11th day the Agni Samyojana will be done, and then the Purnahuti
celebration will be taking place. So with these words, with these humble words, we would like to continue our program. All of you must participate and bless every one of us we have gathered here. Thank you. गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ब्रह्मणस्पद आनश्रण्वन्नोतिभिः स्वेदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती नाममित्रियवतो आनो दिवो बृहतः पर्वताता सरस्वती यजतागन्धयज्ञम् हवन् देवी जुजुषाणा घृताति शग्वान्नो वाचपुषति शृणोतु शास्त्रम् शारीरमीमांसा देवस्तु परमेश्वरः आचार्याः शङ्कराचार्याः सन्तु मे जन्म जन्मनि यो वेदादौ स्वरः प्रोक्तो वेदाङ्गेषु प्रतिष्ठितः तस्य प्रभुर्यस्य महेश्वरः सद्गुरुचरणारविन्दाभ्याम् नमः यो माग्ने भागिनकम् सन्तमथा भागम् चिकीर्षति भागमग्नेदम् गुरु मामग्ने भागिनम् गुरु भाग्यदेवतायै नमः भद्रम् दधातु ॐ शान्तिः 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 सहस्रवृतियम् भूमिः परव्योम सहस्रवत् अश्विना भुज्यो नासत्या विश्वस्य जगतस्पति आया भूमिः पतिर्व्योमा पुत्रो बृहस्पति रुद्रः श्वेत आदित्यः ताम्रो अरुणः दम्पती एव भवतः रुद्रश्च वैद्युतश्च रुद्रः वैद्युत आदित्यस्य दम्पती एव भवतः सूक्ष्माजनीहारश्च वैद्युतस्य नीहारः श्रेयगम् रात्रि गर्भिणी पुत्रेण संवसति एतदुल्बणम् यद्रात्रौ रश्मयः गर्भिण्या उल्बणम् एवमेतस्या उल्बणम् एवं वेदा आदित्यः पुण्यस्य वत्सः पवित्रवन्तः परिवाजमासते महासमुद्रम् वरुणस्थिरो दधे पवित्रम् ते विततम् ब्रह्मणस्पते समुर्धात्राणि पर्ये विश्वतः अतप्ततनर् शता सयित्वहं तत्समाशता असतः सत्येन दक्षोः शयः सप्तात्रिश्च यत् सर्वे त्रयो अगस्त्यश्च क्षत्रे संकृतो वसन् अथ सवितुष्या वा स्वस्यावर्तिकामस्य निहिता स उच्चा ददृशे अदब्धानि वरुणस्य व्रतानि आकाशश्चन्द्रमा नक्षत्रमेति तत्सवितुर्वृणीमहे वयम् देवस्य भोजनम् श्रेष्ठकम् सर्वधातमम् सुरम्भरस्य धीमहि वागोह च सविता त्रिवेणे सर्वान् दिवो अन्धसः तन्तान्यभवन्ति सम्भविष्यामः नाम नामैव नाम मे सकम्पमानस्त्यस्मि स्थावरोऽस्मि भजङ्गमः भूतान्ययक्षत भूतानि बन्ध्योऽस्म्यहम् विभुः आहुमे पुंस आहुः दक्षिण्वान्न विजेतदन्तः वीर्यः पुत्रः स इमाचिकेताविजानात् सवितुः पिता अन्धो मणिमविन्दत् देवः प्रत्यमुञ्चत् असुष्टता ऊर्ध्वमूलमवाक्ताखम् सम्प्रति
जातु जनः श्रद्धध्यात् असितम् मृदितम् गीतम् मृदम् जीवम् च यत्किञ्चित् शक्यस्त्रश्यध्यायते पुत्रो निरृत्या वै देहः मणिमविन्दते ग्रीवः प्रत्यमुञ्जते विदित्वा नगरम् प्रविशेदशौचरित्वा प्रविशेदम्भवस्य व्रतम् आतमग्ने रथम् तिष्ठा एकाश्वमेकयोजनम् एकचक्रमेकधुरम् विभविष्यति न व्यथते स्याक्षो यातु सज्जते श्वेतान् रोहितागिश्चाग्नेः एकया च दशभिश्च स्वभूते वाभ्यामिष्टये विगुंशत्या च दशभिश्चवासे त्रिगुंशता च आतनुष्वप्रतनुष्वाहरदधातु ॐ शान्तिः आत्मानगुं शिवात्मानगुं श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवीतिनम् व्याघ्रचर्मोत्तरीयम् च वरेण्यमभयप्रदम् कमण्डलवक्षसूत्रे च ददानम् शूलपाणिनम् ज्वलन्तम् पिङ्गलजटम् शिखामध्योदधारिणम् वृषस्कन्धसमारूढम् देहार्द्रधारिणम् अमृतेनाप्लुतम् भ्रष्टम् दिव्यभोगसमन्वितम् दिग्देवतासमायुक्तम् सुरासुरनमस्कृतम् नित्यम् च शाश्वतम् शुद्धम् द्रवमक्षरमव्ययम् सर्वव्यापिनमीशानम् रुद्रम् वै विश्वरूपिणम् एवम् ध्यात्वा द्विजः सम्यक् कृतो यजनमारभेत् प्रजनने ब्रह्मा तिष्ठतो आदयोर्विष्णुस्तिष्ठतो हस्तयोर्हरस्तिष्ठतो वाक्कोरिन्द्रस्तिष्ठतो यतने अग्निस्तिष्ठतो हृदये शिवस्तिष्ठतो कण्ठे वसवस्तिष्ठन्तो नासे वसवस्तिष्ठतो नासिकयोर्वायुस्तिष्ठतो नयनयोश्चन्द्रादित्योतिष्ठेताम् कर्णयोर्विष्णोतिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तो मूर्ध्यादित्यास्तिष्ठन्तो शिरसिंहादेवस्तिष्ठतो शिखायाम् वासुदेवस्तिष्ठतो पृष्ठेनागीतिष्ठतो पुरतशूलीतिष्ठतो आश्रयो शिवाशङ्करौ तिष्ठेताम् परिवृतास्तिष्ठन्तो सर्वेष्वङ्गेषु सर्वा देवता यथा स्थानम् तिष्ठन्तो माम् रक्षन्तो सर्वान् महाजनान् रक्षन्तो अग्निर्मेवाधिष्ठितः आदिमेः प्राणेश्वरः ब्रह्मणि सूर्यो मे चक्षुषि श्रितः ब्रह्मणि चन्द्रमा मे मनसि श्रितः ब्रह्मणि सोमे श्रोत्रे ब्रह्मणि आपो मे रेतसश्रिताः अमृतम् ब्रह्मणि दिवि मे शरीरे श्रिता वनस्पतयो मे लोमशुश्रिताः हृदयम् मये अमृते ब्रह्मणि मे बले श्रितः बलम् हृदये मयि अमृतेः ब्रह्मणि अर्जुन्यो मे मूर्ध्यश्रितः हृदयम् मयि अमृते ब्रह्मणि ईशानो मे मन्यौ श्रितः ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये ब्रह्मणि आत्मा पुनरायुरागात् प्राणः पुनरापोधमागात् विश्वानरोरस्तुभिर्वावधानः तस्तिष्ठत्वमदस्य गोपाः एवं यथा लिङ्गमङ्गानि संवृज्य आत्मा वहन्तो हरयः सचेतसः श्वेतैरश्वे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् गौरीमिमां
शिवाय सलिलानि दक्षत्ते कपदे द्विपदे सा चतुष्पदे नवपदे बहुपदे नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते स्तुधन्वने बाहुभ्यां तदे नमः ॐ ह्रीं नमः शिवाय सद्यो जातं प्रपद्यामि अस्यां प्रतिमायां देव्याख्यरुद्राणि समेत महादेव इत्यादि एकादश रुद्रान् आवाहयामि स्थापयामि पूजयामि यात यशस्शिवतमा शिवम् ॐ ह्रीं नमः शिवाय सद्यो जाताय वै नमो नमः रत्नसिंहासनार्थं पुष्पाणि समर्पयामि याते रुद्रशिवा ॐ ह्रीं नमः शिवाय भवे भवे नाति भवे भवस्व मां पादयोः पाद्यं समर्पयामि यामिषं गिरिशन्तहस्ते बिभर्षस्तवे ॐ ह्रीं नमः शिवाय भवोद्भवाय नमः हस्तयोः अर्घ्यं समर्पयामि शिवेन वचसा ॐ ह्रीं नमः शिवाय वामदेवाय नमः मुखे आचमनीयं समर्पयामि अध्यवोचदति वक्ता ॐ ह्रीं नमः शिवाय ज्येष्ठाय नमः शुद्धोदकस्नानं हिरण्यवर्णाश्वजयः पावकाया सुजातः कश्यपो आदित्यात्मने श्रीरुद्राय नमः मलापकर्षणस्नानं समर्पयामि अथ फलपञ्चामृतस्नानम् ॐ फलपञ्चामृताधिष्ठानदेवताभ्यो नमः सकलाराधनैस्वर्चितम् आप्यायस्व समेतु ते विश्वतः सोम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्वमा अग्निमीळे पुरोहितं यज्ञस्य देव मृत्युजम् आप्यायस्वमतिं तव सोम विश्वाभिरोतिभिः सप्रथस्तमः लेपयागुंसि समुयन्तु वाजाः संवृष्णियान्यभिमातिशाहः आप्यायमानो अमताय सोमति विश्ववाक्यस्युत्तमानि धिष्वा महादेव इत्यादि एकादश रुद्रेभ्यो नमः क्षीरस्नानं समर्पयामि क्षीरस्नानानन्तरं शुद्धोदकस्नानं परिकल्पयामि ॐ दधिक्रावण्णो अकारिषं विष्णोरस्तस्य वाजिनः विरोमुखाकरत्मनायोगं शिदार्हते आदधिक्राशवसा पञ्चकृष्टी सूर्य इव ज्योतिषा सहस्रसाश्चतसा वाद्यर्वा पुनक्तमध्वासभिमावजागुंसि दद्धास्नपयामि शुक्रमसि ज्योतिरसि तेजोसि देवो छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः घृतमस्य यो निर्घृते श्रुतो घृतमवस्य धामा विश्वधमावहमादयस्व स्वाहा घृतं वृषभवक्षिहव्यम् आज्येन स्नपयामि मधुवातारतायते मधुक्षरन्ति सिन्धवः भीर्नः सन्तोषधीः नग्नमुदोषसि मधुमध्वार्किमधुम्नजः नस्तु नः पिता नो वनस्पतिर्मधुमागम् असुसूर्यः दीर्घावो भवन्तु नः मधुरास्नपयामि स्वादुः पवस्वदिव्याय जन्मने स्वाविन्द्राय स्ववीतुनाम्ने आदर्मित्राय वरुणाय वायवे बृहस्पतये प्रथमां मदाभ्यः
शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रकम् हिरण्यम् अध्यः सम्भूतमृतम् प्रजासो सम्भरन्नुत्तरतो निधाय प्रयच्छन्दुरितिन्दरेयम् शर्करया स्नपयामि ॐ इन्द्रो ज्येष्ठामनुनक्षत्रमेति यस्मिन् वृत्रम् वृत्रतो ज्येष्ठतारा तस्मिन् वयममृतम् दुहाना हृदन्तरे मधुरितन्दुरिष्टिम् पुरन्दराय वृषभाय कृष्णवे सहमानाय मीढुजे ज्येष्ठा मधुमद्वहाना पुरङ्गुणोदगिजमानाय लोकम् मूलम् प्रजाम् वीरवतीम् विधेया परात्येतुनिरतिः पराजा नक्षत्रम् पशुभिः समक्तम् अहर्भोजाद्यजमानाय मह्यम् अहर्नो अद्य सुविते दधातु मूलन्नक्षत्रमिति यद्वदन्ति प्राचीम् वाचा निरृतिन्नुदामि शिवम् प्रजाजी शिवमस्तु मह्यम् या दिव्या आपः पयसा सम्बभूवः अन्तरिक्षवदपार्थिवीर्याः सामषाढावनुयुन्त्रिकामम् तारावत्यज्ञस्यो न भवन्तो याश्चकोप्यायाश्च नाद्याः समुद्र्याः याश्च वैशन्ते ऋतप्रासजीर्याः सामषाढामधुभक्षयन्ति तारावत्यज्ञस्यो न भवन्तो अन्नो विश्वे उपशृण्वन्तु देवाः षाढाभिसंयन्तु यज्ञम् नक्षत्रम् प्रथताम् पशुभ्यः पशुर्वष्टिर्यजमानाय कम्पता कन्यायुवतयः सुपेशसः कर्मकृतः सुकृतो वीर्यावतीः देवान् अभिषा वर्धयन्ति षाढापामवयान्तु यज्ञम् यस्मिन् ब्रह्माभ्यजयत् सर्वमेतत् अमुञ्जलोकमिदमोच सर्वम् तन्नो नक्षत्रमभिजिद्विजित्य विजम् दधात्वहनीयमानम् लोको ब्रह्मणा सञ्जितेमो तस्मिन् वयम् प्रतनाः सञ्जयेम देवासो न जानन्तु कामम् शृण्वन्ति श्रोणामृतस्य गोपामस्यापशृणोमि वाचम् महीम् देवीम् विष्णुपत्नीमजोज्यामेनागजामः मेधा विष्णुरुकायो विचक्रमे हेन्दिवम् पृथिवीमन्तरिक्षम् श्रोणेति श्रवैच्छमाना यज्ञश्लोमैजमानाय कृण्वति अष्टौ देवावसवः सोम्यासः देवी विजराष्टविष्ठाः यज्ञम् पान्तु रजसः पुरस्तात् वत्सरेण ममदज्ञ स्वस्ति नः पान्तु वसवः पुरस्तात् खिन्नतोऽभयम् दृष्टविष्ठाः नक्षत्रमभिसंविशामानो अरातिरकशकम् सागन्ने आदित्यात्मने श्रीरुद्राय नमः फलस्नानम् समर्पयामि याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः प्रसोदास्तानो मञ्जन्तु कुम्भसः प्रसोपतिः फलिनीरफला उतारिव सजित्वरीर्वीरधपायष्णवः स्नानम् समर्पयामि गन्धद्वाराम् दुरादर्शाम् नित्यपुष्टाङ्गलेषणी ईश्वरीगुम् सर्वभूतानाम् तामिहोमः पजेष्टिजम् महादेव इत्यादि एकादश रुद्रेभ्यो नमः दिव्यपरिमळ गन्धोदकेन स्नपयामि योपाम् पुष्पम् वेद पुष्पवान् वनावाहम् पुष्पवान् भवति पुष्पम् पुष्पवान् वनावाहम् पुष्पवान् भवति पुष्पोदकेन स्नपयामि आयने ते परायणे पुण्डरीगासभङ्गस्य गृहा इमे तोदकेन स्नपयामि सुवर्णकम् हिरण्यमभवत् सुवर्णस्य हिरण्यस्य जन्म सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति नवरत्नखचितसुवर्णोदकेन स्नपयामि मानो महान्तमुतमानो मानोऽधीः पितरम् मादमादरम् प्रियामानस्तनवोरुद्रीषः वीरान् मानो रुद्रभाभितोऽवधेर्हविष्मन्तो नमसा विधेमते परिमलभस्मोदकेन स्नपयामि त्र्यम्बकं यजामहे सुगन्धिम् पुष्टिवर्धनम् स्फटिक रुद्राक्षोदकेन स्नपयामि नमो बिल्मिने च नमः श्रुताय च श्रुतसेनाय च
अन्वोदकेन स्नपयामि काण्डात् काण्डात् प्ररोहन्ति परुषः परुषः परे देवानो दूर्वे प्रतनुसहस्रेण हृदेन च उद्बोधकेन स्नपयामि अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसाधारयिष्यामि पदे भूमिर्धेनुर्धरणी लोकधारिणी हरिद्रोदकेन स्नपयामि या गुङ्गूर्यासिनी वाली या धाकाया सरस्वती राणीमप्प ऊतजे वरुणानीं स्वस्तजे कुङ्कुमोदकेन स्नपयामि विविश्रयस्वान्तरिक्षे तस्पृथिव्या सम्भव ब्रह्मवत्कसमसि ब्रह्मवत्कसायत्वा जोजगं वैकल्पयामि अस्य श्रीरुद्रस्य प्रश्नस्य अघोरऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्री अतिरुद्राख्य महाप्रायश्चित्तमङ्गलशिवाराधन कर्माङ्ग दीक्षा समेत आदित्यात्मक श्रीरुद्रप्रसाद सिद्ध्यर्थम् अन्योन्य सहायेन 11 वार रुद्रजपाभिषेके विनियोगः।